विश्वस्याभिनवोन्मेषान् दिव्यवाचा विवृण्वति सेयं साप्ताहिकी सद्भिः सेव्यतां संवितन्वति। सुरभारती समुपासकाः प्रियाः श्रोतारः, भवतां समेषां हार्दिकं स्वागतम् अभिनन्दनं च। आकाशवाण्याः संस्कृत साप्ताहिकीति श्रव्य संस्कृत पत्रिकायाः नूतनम् अङ्कम् आदाय पुनरेकदा उपस्थितः अस्मि अहं दिव्यानन्द झाः। प्रियाः श्रोतारः, मधुरेण आरम्भं कुर्मः। सम्प्रति एकं सुभाषितं प्रस्तौति मधुरेण स्वरेण मम सहयोगी रूपलाल शर्मा, श्रूयतां भवद्भिः। नहि कश्चिद् विजानाति किं कस्य श्वः भविष्यति, अतः श्वः करणीयानि कुर्यादद्यैव बुद्धिमान्। अर्थात किसी को नहीं पता कि कल क्या होने वाला है, इसलिए जो भी कार्य करना है उसे आज ही कर लें, यही बुद्धिमत्ता है। अहो, सुष्ठु उक्तम्। मित्राणि, अग्रेसरामः सम्प्रति प्रसंग प्रभागं प्रति, यत्र अद्य अस्माकं सहयोगी नरेन्द्र दत्त सीमवालः लयतालपूर्वकं शिव पंचाक्षर स्तोत्रं प्रस्तौति। नागेन्द्रहाराय त्रिलोचनाय भस्मांगरागाय महेश्वराय, नागेन्द्रहाराय त्रिलोचनाय भस्मांगरागाय महेश्वराय, नित्याय शुद्धाय दिगंबराय तस्मै नकाराय नमः शिवाय। नित्याय शुद्धाय दिगंबराय तस्मै नकाराय नमः शिवाय, नमः शिवाय, नमः शिवाय, नमः शिवाय, ओम नमः शिवाय। मंदाकिनी सलिलचंदन चर्चिताय नंदीश्वर प्रमथनाथ महेश्वराय, मंदार पुष्प बहुपुष्प सुपूजिताय तस्मै मकाराय नमः शिवाय। मंदार पुष्प बहु पुष्प सुपूजिताय तस्मै मकाराय नमः शिवाय, नमः शिवाय, नमः शिवाय, नमः शिवाय, ओम नमः शिवाय। शिवाय गौरी वदनाब्जवृन्द सूर्याय दक्षाध्वरनाशकाय, श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय। श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय, नमः शिवाय, नमः शिवाय, नमः शिवाय, ओम नमः शिवाय, नमः शिवाय, नमः शिवाय, नमः शिवाय, ओम नमः शिवाय। वसिष्ठ कुम्भोद्भव गौतमार्य मुनीन्द्र देवार्चित शेखराय, चन्द्रार्क वैश्वा नरलोचनाय तस्मै वकाराय नमः शिवाय।
चंद्रार्कवैश्वा नरलोचनाय तस्मै वकाराय नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय ॐ नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय ॐ नमः शिवाय यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगंबराय तस्मै वकाराय नमः शिवाय दिव्याय देवाय दिगंबराय तस्मै यकाराय नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय ॐ नमः शिवाय। अहो सुमधुरा स्तुतिः। अयि जागरूकाः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विकः वृत्तान्तः। अद्य अशेष जगतः साप्ताहिक्यः वार्ताः आदाय उपस्थितास्ति अस्मदीया सहयोगिनी सुषमा कुमारी। प्रशासनेन संसदः प्रावृट् सत्रात् प्राक् सर्वदलीयोपवेशनम् आकारितम्। IIT इत्यस्य संस्थानस्य एकः परिसरः तंजानिया देशस्य जांजीबर नगरे स्थापयिष्यते। विदेश मन्त्रालयेन उक्तं यत् कनाडा देशे भारत विरोधि तत्त्वानि अभिव्यक्तेः स्वतन्त्रतायाः दुरुपयोगं कुर्वन्ति। प्रधानमन्त्रिणा नरेन्द्र मोदिना जापान भारत संघयोः अध्यक्षेण जापान देशीयेन पूर्व प्रधानमन्त्रिणा योशिहिदे सुगा वर्येण समं सम्भाषणं विहितम्। भारतीय अंतरिक्ष अनुसंधान संघटनम् इसरो इत्येतत् चंद्रयान तृतीयम् इत्येतत् चतुर्दश दिनांके श्रीहरिकोटातः प्रक्षेपयिष्यति। राष्ट्रपतिः द्रौपदी मुर्मुः नागपुरे तत्रत्य राजभवने जनजातीय समूह सदस्यैः साकं संवादम् आचरिष्यति। भाजपा दलस्य राष्ट्रीय अध्यक्षेण जेपी नड्डा राजनैतिक मिशन प्रमुखैः साकं मेलितवान्। श्रुताः अस्माभिः साप्ताहिक्याः वार्ताः। मान्याः श्रोतारः, अद्य ज्ञानविज्ञानाख्ये साक्षात्कार प्रभागे अस्माभिः साकं संवादाय उपस्थिताः विद्यन्ते श्री जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य कुलपतयः आचार्यवराः प्रोफेसर रामसेवक दुबे महाभागाः। सम्प्रति अस्मदीय सहयोगिना सुनील जोशिना साधितेन संवाद माध्यमेन जानीमः भारतीय ज्ञान प्रवाहं प्रति दुबे महाभागानां विचारान्। अद्य अस्माभिः सह आकाशवाण्यां समुपस्थिताः सन्ति श्री जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य यशस्विनः कुलपतयः प्रोफेसर रामसेवक दुबे वर्याः। आचार्याः, सुस्वागतम् अत्र भवताम्। धन्यवादाः। अथ च आकाशवाणी माध्यमेन संयुक्तानाम् अत्र भवतां समेषां समादरणीय सदस्यानां कृते मम प्रणामाः। आचार्याः, श्री जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालये संस्कृत अध्ययन अध्यापनस्य कथम् अस्ति वैशिष्ट्यम्? मान्याः, अखिल भारत देशालङ्कारभूतस्य जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य अध्ययन अध्यापन संस्कृतेः तथा च अस्य प्रतिष्ठायाः विषये वेदां कुर्वाणस्य अद्य अतीव मम मुद्यते मे मनः। अस्मिन् विश्वविद्यालये योग वेद दर्शन साहित्य व्याकरण ज्योतिष शिक्षाद्याः संकायाः सन्ति। योगसाधना विभागस्य कीर्तिस्तु जगत विश्रुता। अधीत्य अस्मिन् योग विभागे निष्णाताः छात्राः सम्प्रति विदेशेषु योगाचार्येण रूपेण कार्यं कुर्वन्ति।
सहस्राणां छात्र छात्रीणां संख्या संबलितस्य अस्य विश्वविद्यालयस्य अनुसंधान केन्द्रे शताधिकाः तावत् अनुसंधातारः गवेषणारताः विविधेषु क्षेत्रेषु अस्मिन् विश्वविद्यालये सप्तविंशति पाठ्यक्रमाः प्रचलन्ति ये खलु छात्राणां कृते बहूपयोगिनः वर्तन्ते। आचार्याः, संस्कृतस्य उत्कर्षाय भवतां विश्वविद्यालये नूतन शिक्षा नीतिः कथम् आचर्यते? भारत सर्वकारेण प्रस्ताविता तथा च छात्राणां हिताय विद्वद्भिर्निर्मिता इयम् अभिनवा शिक्षानीतिः निश्चप्रचं प्रशंसनीया वर्तते। अस्माकं विश्वविद्यालये नूतनशिक्षानीतेः परिपालनविषये शिक्षकाणां समितयः सन्निद्धाः वर्तन्ते। इयं शिक्षानीतिः छात्राणां कृते कथम् उपयोगी भविष्यति, नवशिक्षानीत्यानुसारेण निर्मितस्य अस्य पाठ्यक्रमस्य विषये तेषाम् अभिरुचिः कथं वा स्यात्, संस्कृतस्य भारतीयसंस्कृतेः समुन्नतये कथं वा सफलताम् उपलप्स्यते, अस्मिन् विषये विद्वांसः शिक्षकाः अस्मिन् विश्वविद्यालये सततसन्नद्धाः सन्ति। आचार्याः, ये खलु भारतेतरजनाः वैदेशिकाः सन्ति, ते कथं भारतीयज्ञानविज्ञानपरम्परां संस्कृत अध्ययनं प्रति प्रेरिताः भवेयुः इति विषये को अस्ति भवतां विचारः? एवं तु जानन्त्येव भवन्तः सर्वे यत् विदेशेषु ये भारतप्रेमिजनाः अथवा ये च खलु वैदेशिकाः अपि सन्ति तेषां समेषां मनसि सम्प्रति संस्कृतभाषायाः वैज्ञानिकत्वात् अभिरुचिः उत्पन्ना भवति। अस्यां भाषायाम् उपनिबद्धेषु शास्त्रेषु च विषये एकः स्वाभाविकः अनुरागः दृश्यते तेषां मनसि, जिज्ञासवस्ते सन्ति, तेषां मनसि संस्कृतशास्त्राणां प्रति विचिकित्सा पिपासा जिज्ञासा भवति। संस्कृतविद्यायाः विषये, योगशास्त्रस्य विषये, कर्मकाण्डस्य वा विषये बलवती जिज्ञासा दृश्यते तेषां मनसि। पुनश्च विदेशेषु धनधान्यसम्पन्नानां जनानां कृते भवतु सर्वाः सुखावाः भोगविलासव्यवस्था, परन्तु तेषां मनसि शान्तेरभावः दृश्यते, अशान्तचित्तास्ते इतस्ततः विचरन्ति, अतश्च शान्तिप्राप्ते वैदेशिकाः अत्रैव भारतदेशे आगच्छन्ति, अत्रागत्य वेदान्तादिशास्त्राणि पठन्ति, योगसाधनाविषये ज्ञातुमिच्छन्ति, एतावता संस्कृतशास्त्रस्य प्रचारः प्रसारः स्वयमेव अस्य प्रेरकः भवितुम् अर्हति। अस्य कृते आन्लैन् माध्यमेन यूट्यूब् फेस्बुक् गूगल् मीट् आदिमाध्यमेन प्रदत्तानि व्याख्यानानि अपि प्रेरकाः भवितुम् अर्हन्ति। आचार्याः, भवद्भिः संस्कृतस्य समुन्नत्यै अहर्निशं कार्याणि क्रियन्ते। आकाशवाण्याम् अस्य विशिष्टसंवादाय भवद्भ्यः धन्यवादाः। नमो नमस्ते। नमो नमः सर्वेभ्यः सर्वाभ्यश्च, ये खलु सम्प्रति शृण्वन्ति इयं वार्ता। आचार्यवराणां प्रोफेसर रामसेवक दुबे महाभागानां प्रेरकानि वचनानि श्रुत्वा जाताः वयम् अतितराम् आप्लाविताः। अयि संस्कृत समाराधकाः, आगच्छन्तु संस्कृत दिग्दर्शनी प्रभागे, यत्र विश्वस्मिन् अपि विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीयः सहयोगी पुरुषोत्तम शर्मा। केन्द्रीय संस्कृत विश्वविद्यालयस्य भूगोल परिसरे सोमवासरे गुरुपूर्णिमा महोत्सवः आमानितः। अत्रावसरे शैक्षणिक सत्रस्य आरम्भोऽपि सञ्जातः। उज्जयिन्यां त्रिवेणी संग्रहालयस्य सभागारे मध्यप्रदेशस्य संस्कृतविभागस्य महर्षि पाणिनी संस्कृत वैदिक विश्वविद्यालयस्य च संयुक्त तत्वावधाने सोमवासरे व्याख्यानमेकम् आयोजितम्। गुरुपूर्णिमावसरे आयोजिते व्याख्याने वर्तमानपरिप्रेक्ष्ये गुरुशिष्यपरम्पराः इति विषये विद्वद्भिः निजविचाराः प्रस्तुताः। रामटेकस्थे कविकुलगुरुकालिदासंस्कृतविश्वविद्यालयस्य योगविज्ञानसमग्रस्वास्थ्यविभागाभ्याम् अन्ताराष्ट्रिययोगदिवसावसरे आरब्धा सङ्खनादप्रतियोगिता गुरुपूर्णिमावसरे सम्पन्ना। सोमवासरे विश्वविद्यालयस्य कुलपतिः प्रोफेसर हरिराम द्विवेदी सङ्खनादस्पर्धायाः विजेतृभ्यः पुरस्कारान् अयच्छत्।
गुरुवासरे दिल्ली विश्वविद्यालयस्य स्वामी विवेकानंद महाविद्यालयेन दिल्ली संस्कृत अकादम्याः च संयुक्त तत्वावधाने भारतीय आख्यान परंपरा इति विषये संगोष्ठी आयोजिता। अस्यां संगोष्ठ्यां प्रोफेसर कपिल कपूरः, प्रोफेसर ओमनाथ विमली, डॉक्टर कृष्ण कुमार शर्मा च निज व्याख्याने भारतीय ज्ञान परंपरां संस्कृताधारितां प्रोक्तवन्तः। एवमेव सर्वत्र अविरलं प्रवहतु संस्कृतधारा सततम् इति वयं कामयामहे। अयि रसिकाः श्रोतारः, आगच्छन्तु बालमनोवल्लरी प्रभागे। अत्र अद्य एकां कवितां श्रावयति मम सहयोगिनी साधना शर्मा। बालाः किं भवन्तः रीन रीन को अवे कवितां श्रुतवन्तः? इदानीम् अहं तस्यैव अनुवादं श्रावयामि। वर्षे वर्षे दूरं गच्छ, अपरे दिवसे पुनरागच्छ। रामः क्रीडितुमिच्छति, कृष्णः खेलितुमिच्छति। पुनः श्रावयामि, ध्यानेन शृण्वन्तु। वर्षे वर्षे दूरं गच्छ, अपरे दिवसे पुनरागच्छ। रामः क्रीडितुमिच्छति, कृष्णः खेलितुमिच्छति। अहो, रुचिकरा बालकविता। मान्यः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगिनी मुदिता वीतालः प्रस्तौति राष्ट्रियैक्यद्योतकं संस्कृत हिन्दी मराठी भाषासङ्गमम्। प्रथमं वाक्यमस्ति, अशोकस्तम्भः भारतस्य राष्ट्रियचिह्नम् अस्ति। पहला वाक्य है, अशोक स्तंभ भारत का राष्ट्रीय चिन्ह है। मराठी में अशोक स्तंभ भारताचे राष्ट्रीय चिन्ह आहे। द्वितीय वाक्यमस्ति, इदं चिन्हं अशोकस्य सिंहस्तंभस्य अनुकृति ही वर्तते। दूसरा वाक्य है, यह चिन्ह अशोक के सिंहस्तंभ की अनुकृति है। मराठी में हे चिन्ह अशोकाच्या सिंहस्तंभाची अनुकृती आहे। तृतीयं वाक्यमस्ति, अशोकस्य सिंहस्तंभः सारनाथ स्थिते संग्रहालये सुरक्षितः अस्ति। तीसरा वाक्य है, अशोक स्तंभ सारनाथ स्थित संग्रहालय में सुरक्षित है। मराठी में अशोकाचा सिंहस्तंभ सारनाथ येथील संग्रहालयात सुरक्षित ठेवलेला आहे। चतुर्थं वाक्यमस्ति, मूलस्तंभस्य शीर्षे चत्वारः सिंहाः सन्ति। चौथा वाक्य है, मूलस्तंभ के शीर्ष पर चार सिंह है। मराठी में मूलस्तंभाच्या शीर्ष भागावर चार सिंह आहेत। पंचमं वाक्यमस्ति, मुंडकोपनिषदः सत्यमेव जयते वाक्यम अपि अत्र लिखितम् अस्ति। पांचवा वाक्य है, मुंडकोपनिषद का सत्यमेव जयते वाक्य भी यहाँ लिखा गया है। मराठी में मुंडकोपनिषद चे सत्यमेव जयते हे वाक्य पण इथे लिहिलेले आहे। धन्यवाद। संस्कृत भाषाया सह मराठी भाषाया अयम संयोग स्यात् नूनम आह्लादकरः ज्ञानवर्धकश्च। मित्राणि, इदानीं आन्वीक्षिकी इत्याख्ये प्रभागे इतिहासगतानां कतिपयानां घटनानां उल्लेखो विधीयते। जुलाई मासस्य षष्ठे दिनांके आमानिता शिक्षाविदः भारतीय जनसंघ संस्थापकस्य च डॉक्टर श्यामा प्रसाद मुखर्जिनः जयंती। अस्मिन्नेव दिने आसीत् प्रथितायाः समाजोन्नायिकायाः लक्ष्मीबाई केलकरस्य जन्मतिथिः। सहृदयाः श्रोतारः, भवद्भिः सह संवाद प्रवर्तनस्य प्रत्यावर्तन वेला सम्प्रति समापन्नास्ति। इमं कार्यक्रमम् उपसंहर्तुम् अनुज्ञायताम् एष दिव्यानन्दः। संस्कृत साप्ताहिकी इति कार्यक्रम विषये भवन्तः स्वकीयान् उद्गारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल सङ्केतः अस्ति sanskritasaptahiki@gmail.com। अग्रिमे सप्ताहे अस्मिन्नेव काले एकम् अभिनवम् अंकम् आदाय पुनः उपस्थास्यामहे। भवेत् तावत् मंगलम्। जयतु संस्कृतम्, जयतु भारतम्।